श्री गणपति अथर्वशीर्ष। श्री गणेशाय नमः। ओम भद्रं कर्णेभिः शृणुयाम देवाः, भद्रं पश्येमाक्षभिर्यजत्राः, स्थिरैरङ्गैस्तुष्टुमांस्तनूभिः व्यशेमदेवहितं ददायुः। ओम स्वस्ति न इन्द्रो वृद्धश्रवाः, स्वस्ति नः पूषा विश्ववेदाः, स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः, स्वस्ति नो बृहस्पतिर्दधातु। ओम नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खल्विदं ब्रह्मासि, त्वं साक्षादात्मासि नित्यं। वृत्तं वच्मि सत्यं वच्मि, अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुज्ञानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवउत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः, त्वं आनन्दमयस्त्वं ब्रह्ममयः, त्वं सच्चिदानन्द-अद्वितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वयि ज्ञानमयो विज्ञानमयोऽसि। सर्वै जगदिदं तत्त्वो जायते, सर्वै जगदिदं तत्त्वस्तिष्ठति, सर्वै जगदिदं त्वयि लयमेष्यति, सर्वै जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः, त्वयि चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वं अवस्थत्रयातीतः, त्वं देहत्रयातीतः, त्वं कालत्रयातीतः, त्वं मूलाधारो स्थितोऽसि नित्यं, त्वं शक्तित्रयात्मकः, त्वं योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा, त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्वास्वरों गणादिं पूर्वमुच्चाय वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसीतं तारेण रुद्धम्। एतत्तव मनुस्वरूपं गकारः पूर्वरूपम्, अकारो मध्यमरूपम्, अनुस्वाराश्चान्त्यरूपं, बिन्दुत्तररूपं, नादसन्धानं, संहितासन्धिः। सैषा गणेशविद्या गणकऋषिः, निश्चृतगायत्री छन्दः, गणपतिर्देवता। ओम गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि, तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुरस्तं पाशमङ्कुशधारिणं, हृदये च वरदं हस्तैर्बिभ्राणं मूषकध्वजं, रक्तलम्बोदरं शूर्पकर्णकं रक्तवाससं, रक्तगन्धानुलिप्तांग रक्तपुष्पैः सुपूजितं, भक्तानुकम्पिनं देमयि जगत्कारणमच्युतम्। आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम्, एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये, नमो गणपतये, नमः प्रथमपतये, नमस्तेस्तु लम्बोदरायैकदन्ताय विघ्ननाशिने शिवसूताय श्रीवरदमूर्तये नमो नमः। एतत् अथर्वशीर्षं योधिते, स ब्रह्म भूयाय कल्पते, स सर्वतः सुखमेधते, स सर्वविघ्नैर्न बाध्यते, स पञ्चमहापापात् प्रमुच्यते। सायमधियानो दिवसकृतं पापं नाशयति, प्रातरधियानो रात्रिकृतं पापं नाशयति, सायं प्रातः प्रयुञ्जानो अपापो भवति, सर्वत्राधियानो पविघ्नो भवति, धर्मार्थकाममोक्षै च विन्दति। इदमथर्वशीर्षमशिष्याय न देयम्, यो यदि मोहात् दास्यति स पापीयान् भवति। सहस्रावर्तनात् ययं काममधिते तं तमनेन साधयेत्, अनेन गणपतिमभिषिञ्चति स वाग्मी भवति। चतुर्थ्यामश्नं जपति स विद्यावान् भवति इत्यर्थवणवाक्यम्। ब्रह्माद्यावर्णं विद्यात् न बिभेति कदाचिनेति, यो दुर्वाङ्कुरैर्यजति
स वैश्रवणोपमो भवति। यो लाजैर्यजति स यशोवान् भवति, स मेधावान् भवति। यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति। यः साढ्यसमेद्भिर्यजति स सर्वल्लभते स सर्वल्लभते। अष्टौ ब्राह्मणान् सम्यग् ग्राहयित्वा सूर्यवर्चस्वी भवति। सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति। महाविघ्नात् प्रमोच्यते, महादोषात् प्रमोच्यते, महापापात् प्रमोच्यते। स सर्वविद् भवति स सर्वविद् भवति य एवं वेद इत्युपनिषत्। ॐ शान्तिः शान्तिः शान्तिः।